वायुवादित्येभ्यः प्राणापानज्ञानेभ्यः स्वाहा इदमग्निवायुवादित्येभ्यः प्राणापानज्ञानेभ्यः नमः ॐ तापो ज्योतिरसोमृतं ब्रह्मभूर्भुवस्वरो स्वाहा ॐ या मेधानेव गणः वितरश्चोपादिते तया मेधया मेधाविनं कुरु स्वाहा ॐ विश्वानि देवकवितरुदानि पराधुव यत्भद्रं दन्नाधुव स्वाहा ॐ अग्नेन यतुपदाराये अस्मान् विश्वानि देववैनः युयोश्चत्वराणवेनो भूयिष्ठा तेन मुक्तिं विधेम स्वाहा ॐ भूर्भुवस्सः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् स्वाहा ॐ तदा मया वददा वेदमाता प्रचोदयन्तां वाममाने प्रजानाम्